श्रीशनैश्चराष्टकम्। दशरथ उवाच कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडाम् तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधारिगजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडाम् तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात् ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधारिगजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळोऽन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडाम् तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय।
प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारिगजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारिगजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारिगजुषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा
गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडातिमन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडातिमन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीटपतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलैर्वैरमाशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडातिमन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्।
ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीट पतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलयैर्वैर्माशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीट पतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलयैर्वैर्माशगुडान्नदाने लोहेरनीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। ग्रहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी। एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। कोळुन्तको रौद्रयमोऽथ बभ्रुः कृष्णः शनिः पिङ्गलमन्दसौरिः। नित्यं स्मरतो यो हरे च पीडां तस्मै नमः श्रीरविनन्दनाय। सुरासुरः किं पुरुषा गणेन्द्रा गन्धर्वविद्याधरपन्नगाश्च पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। नरा नरेन्द्रः पशवो मृगेन्द्रा वन्याश्च ये कीट पतङ्गभृङ्गा पीड्यन्ति सर्वे विषमस्थितेन
तस्मै नमः श्रीरविनन्दनाय। देशाश्च दुर्गाणि वनानि यत्र सेनानिवेशः पुरपत्तनानि पीड्यन्ति सर्वे विषमस्थितेन तस्मै नमः श्रीरविनन्दनाय। तिलयैर्वैरमाशगुडान्नदाने लोहेर्नीलाम्बरदानतो वा पीडाति मन्त्रनिजवासरे च तस्मै नमः श्रीरविनन्दनाय। प्रयागकूले यमुनातटे च सरस्वती पुण्यजले गुहायां यो योगिनां ध्यानगतोऽपि सूक्ष्म तस्मै नमः श्रीरविनन्दनाय। अन्यप्रदेशात् स्वगृहं प्रविष्टस्तदीयवारे स नरः सुखी स्यात्। गृहादतो यो न पुनः प्रयाति तस्मै नमः श्रीरविनन्दनाय। त्रष्टा स्वयंभूर्भुवनत्रयस्य त्राता हरिः संहरते पिनाकी एकस्त्रिधारि गजघोषाममूर्तिस्तस्मै नमः श्रीरविनन्दनाय। शनैष्टकं यः प्रियतः प्रभाते नित्यं सुपुत्रः पशुबान्धवश्च पठेच्च सौख्यं भुवि भोगयुक्तं प्राप्नोति निर्वाणपदं परं सः। इति श्री शनैश्चराष्टकं श्री शनैश्चरार्पणमस्तु। ओम शनैश्चराय नमः।